अष्टचत्वारिंशः सर्गः। कण्डूवनादिविचयः। सहताराङ्गदाभ्यां तु गता स्व हनुमान् कपिः सुग्रीवेण यथोद्दिष्टं तन्देशमुपचक्रमे। स तु दूरमुपागम्य सर्वैस्तैः कपिसत्तमैः विचिनोति स्म विन्ध्यस्य गुहाश्च गहनानि च पर्वताग्रनदीदुर्गान् सरांसि विपुलान् द्रुमान् वृक्षषण्डांश्च विविधान् पर्वतान् घनपादपान् अन्वेषमाणास्ते सर्वे वानराः सर्वतो दिशं न सीतां ददृशुर्वीरा मैथिलीं जनकात्मजां ते भक्षयन्तो मूलानि फलानि विविधानि च अन्वेषमाणा दुर्धर्षा न्यवसंस्तत्र तत्रः स तु देशो दुरन्वेषो गुहगहनवान् महान् निर्जलं निर्जनं शून्यं गहनं रोमहर्षणं त्यक्त्वा तु तन्तदादेशं सर्वे वैहर्यूथपाः तादृशान्यपरण्यानि विचित्य भृशपीडिताः देशमन्यं दुराधर्षं विवेशुश्चाकुतोभयाः यत्र वन्ध्यफलावृक्षा विपुष्पाः पर्णवर्जिताः निस्तोयाः सरितो यत्र मूलं यत्र सुदुर्लभम् न सन्ति महिषा यत्र न मृगा न च हस्तिनः शार्दूलाः पक्षिणो वापि ये चान्येव न गोचराः न यत्र वृक्षानौषध्यो न लता नापि विरुधः स्निग्धपत्रास्थले यत्र पद्मिन्यः फुल्लपङ्कजाः प्रेक्षणीया सुगन्धाश्च भ्रमरैश्च विवर्जिताः कण्डुर्नाम महाभागः सत्यवादी तपोधनः महर्षिः परमामर्षि नियमैर्दुष्प्रदर्शनः तस्य तस्मिन् वने पुत्रो बालको दशवार्षिकः प्रनष्टो जीवितान्ताय कुद्धस्तत्र महामुनिः तेन धर्मात्मना शप्तं कृत्स्नं तत्र महद्वनम् अशरण्यं दुराधर्षं मृगपक्षिविवर्जितं तस्य ते काननान्ताश्च गिरीणां कन्दराणि च प्रभवाणि नदीनां च विचिन्वन्ति समाहिताः तत्र चापि महात्मानो नापश्यन् जनकात्मजां हर्तारं रावणं वापि सुग्रीवप्रियकारिणः ते प्रविश्यातु तं भीमं लता गुल्मसमावृतं तदृशुः क्रूरकर्माणमसुरं सुरनिर्भयं तन्दृष्ट्वा वानराघोरं स्थितं शैलमिवापरं गाढं परिहिताः सर्वे दृष्ट्वा तं पर्वतोपमं सोऽपि तान् वानरान् सर्वान् नष्टास्तेत्यब्रवीद्बली अभ्यधावत संक्रुद्धो मुष्टिमुद्यम्य संहितं तमापतन्तं सहसा वालीपुत्रोऽङ्गदस्तदा रावणोऽयमिति ज्ञात्वा तलेनाभिजघानः स वालिपुत्राभिहतो वक्त्राच्छोणितमुद्वमन् असुरो नृपतद्भूमौ पर्यस्त इव पर्वतः तेऽपि तस्मिन्निरुच्छास्ये वानराजितकाशिनः व्यचिन्वन् प्रायशस्तत्र सर्वं तद्गिरिगह्वरं विचितन्तु ततः कृत्वा सर्वे ते काननं पुनः अन्यदेवापरं घोरं विविशुर्गिरिगह्वरं ते विचित्य पुनः खिन्ना विनिष्पत्य समागताः एकान्ते वृक्षमूले तु निषेदुर्दीनमानसाः इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे कण्डूवनादिविचयो नाम अष्टचत्वारिंशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।